वन्दे संस्कृतमातरं। सर्वेभ्यः सुप्रभातम्। स्वस्ति श्री शार्वरी अधिकाश्वयुज बहुलचतुर्दश्याः शुक्रवासरस्य तदनु 20उत्तरद्विसहस्रवर्षस्य अक्टोबर् 16 दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृतभारती तेलङ्गाणा। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका जाह्नवी पुलवर्ति। वार्तासम्पादकः श्री सामलमोहनवर्यः। अद्यतनवार्ताः। आसियाखण्डे एव सुदीर्घभूगर्भमार्गस्य निर्माणकार्यारम्भं ह्यः केन्द्रमन्त्री श्रीमान् नितिन् गड्करी वर्यः अकरोत्। काश्मीर् वालीतः कार्गिल् पर्यन्तं 14 किलोमीटर् परिमितः दीर्घतमः भूगर्भमार्गः एषः। एतस्य निर्माणकारणात् लद्दाख्तः श्रीनगर् मध्ये आवर्षं प्रयाणं कर्तुं शक्नुमः। एतेन मार्गेण घण्टात्रयात्मकप्रयाणकालः न्यूनः भविष्यति इति। बिहार् निर्वाचने मुख्यमन्त्री नितीश् कुमार् यादव् वर्यः महिलामतदानकर्तॄन् आक्रष्टुं बालिकानां विद्याध्ययनप्रोत्साहनाय च निर्वाचनानन्तरम् इंटर् उत्तीर्णताप्राप्तवतीभ्यः बालिकाभ्यः 25,000 रूप्यकाणि, डिग्री उत्तीर्णताप्राप्तवतीभ्यः बालिकाभ्यः 50,000 रूप्यकाणि च उपायनरूपेण दास्यामः। उद्योगप्रदाने महिलाभ्यः 50% आरक्षणं प्रदास्यामः इति च आश्वासनम् अददात्। आन्ध्रप्रदेशे केन्द्रसर्वकारस्य पञ्चम लाक्डौन् मार्गदर्शकानाम् अनुसारेण सर्वविधपाठशालाः नवम्बर् 2 दिनाङ्कात् क्रमशः उद्घाटयिष्यामः। पाठशालासु करोना निवारणाय सर्वविधनियमान् अनुपालयितुं प्रयतिष्यामहे। आङ्ग्लमाध्यमविषये सर्वोच्चन्यायालयस्य दत्तोत्तरानुसारं व्यवहरिष्यामः इति च विद्याशाखामन्त्री श्रीमान् आदिमूलपु सुरेश् वर्यः अकथयत्। अतिवृष्टिकारणात् भाग्यनगरे विविधप्रान्तेषु बहूनि गृहाणि जलेन निमज्जितानि। कार्यानानि जले प्रवाहेषु विनष्टानि। क्वचित् वृक्षाः पतिताः। 8 जनाः विलुप्ताः च। अतिवृष्टिकारणात् तेलङ्गाणायां प्रायः 5,000 कोटिरूप्यकमितं नष्टं सञ्जातम्। केन्द्रसर्वकारतः 3,300,1,000 कोटिरूप्यकमितं धनसहायम् अपेक्षते इति च मुख्यमन्त्री चन्द्रशेखरराव् वर्यः प्रधानमन्त्रिणे पत्रलेखनाय प्रयतते इति समाचारः। भाग्यनगरे जलप्रलयविषये मुख्यमन्त्री श्रीमान् चन्द्रशेखरराव् वर्यः जलदिग्बन्धबाधितेभ्यः अधिकारिणः शीघ्रतया नित्यावसरवस्तुप्रदानं कुर्युः इति अदिष्टवान्। जलप्लावनेषु मृतकुटुम्बजनेभ्यः 5 लक्ष रूप्यकाणि सहायनिधिरूपेण प्रदास्यामः। पतितानां गृहाणां स्थाने नूतनानि विनिर्मीय दास्यामः इति च समसूचयत्। तेलङ्गाणा सर्वकारपक्षतः भाग्यनगर बृहन्नगरपालिकायै सहायनिमित्तं 5 कोटिरूप्यकाणि प्रदीयते इति समाचारः। भाग्यनगरे जलप्रलयस्य विविधकारणानि अक्रमरूपेण तडागान् मृत्तिकया पूरयित्वा भवननिर्माणं, भूगर्भकुल्यशरावानाम् अर्थात् मैन्होल्स् बन्धनं, जलप्रवेशाय शरावाः जालरूपेण न स्थापनं, मूसीनदी तीरप्रान्तेषु गृहनिर्माणाय अनुमतिप्रदानं, प्लास्टिक् स्यूतानाम् अधिक उपयोगः च। एतैः कारणैः अयं जलप्रलयः मानवदोषैः एव सम्भूतः इति ज्ञायते इति वार्ताः।
अद्यतनसुभाषितम्। कुलीनैः सह सम्पर्कं पण्डितैः सह मित्रताम् ज्ञातिभिश्च समं मेलं कुर्वाणो न विनश्यति। अर्थात यः सत्कुलीनजनैः सह सम्बन्धान् स्थापयति, पण्डितैः सह सहवासं, ज्ञानिभिः सह सर्वदा समभावेन मेलनं च करोति, सः कदापि आपत्सु न पतिष्यति। अस्तु, श्वः नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। पठतु संस्कृतं, जयतु भारतम्।